वृजनम् जीरदानम् कङ्कतो न कङ्कतोऽथो सती न कङ्कतः द्वाविधिप्लुषीजितिन्या अदृष्टा अलिप्सत अदृष्टान्नञ्जायत्यथो हन्तिपरायति अथो अवघ्नति हन्त्यथोऽपि नष्टिविंशति सदा सत्कुशरासो दर्भासस्यैर्याभूता मौञ्जा अदृष्टा वैरिणाः सर्वे सा कन्या लिप्सत निगावो गोष्ठेन सतन्निभृगासो अवीक्षत निकेतभोजनानान्या अदृष्टा अलिप्सत एतवुत्ये प्रत्यदृश्रम् प्रदोषम् तस्कराजिव अदृष्टा विश्वदृष्टाः प्रतिबुद्धा भूतः यौर्वः पिता पृथिवी माता सोमो भ्रातादिश्वसाः अदृष्टा विश्वदृष्टास्तिष्ठते लजता सुखम् ये अंस्याये अङ्ग्याः सूचीकाये प्रकङ्कताः अदृष्टाः किञ्चनेह वः सर्वे साकन्निजस्यत उत्पुरस्तात् सूर्यायेति विश्वदृष्टो दृष्टः अदृष्टान् सर्वान् जम्भयन् सर्वास्य यातु धान्याः उदावत्तदसो सूर्यः पुरुविश्वायुर्वन् आदित्यः पर्वतेभ्यो विश्वदृष्टो दृष्टः सूर्ये विषवासजामिदृतिम् सुरावतो गृहे सोऽजन्नुनमराजिनो भजम् रामादे अस्य योजनम् हरिष्ठामधुत्तामधुला चकार यत्तिकास कुन्तिकासका च घासते विषाम् सोऽजन्नुनमराजिनो भजम् रामादे अस्य योजनम् हरिष्ठामधुत्वामधुला चकार सप्तविष्पुलिङ्गका विषस्य पुष्पमक्षन् ताश्चन्नुनमारम् दिनो वयम् रामारे अस्य योजनम् हरिष्ठामधुत्वामधुला चकार नवानान्नपतीनाम् विषस्य रोपूषीणाम् सर्वासामग्रभन्नामारे अस्य योजनम् हरिष्ठामधुत्वामधुला चकार सप्तमयूर्यः सप्तस्वसारो अग्रुवाः तास्ते विषम् विजभ्रिरगुदकम् कुम्भिनीरिव यत्नकत्पूषुम्भकस्तकम्भिनद्यश्वना ततो विषम् प्रवाह